येनाक्षरसमाम्नायमधिकं यमहेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। First we will do the practice. चतुर्थपादस्य अभ्यासं कुर्मः। तृतीये अध्याये चतुर्थः पादः। Those who would like to chant, kindly raise your hand. जानकी भगिनी, जानकी राजाराम भगिनी। नमस्ते महोदय। नमस्कारः। अथ पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः। धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे लोटौ ह्रस्वौ वाच तद्भमोः समुच्चयेऽन्यतरस्यां यथा व्यत्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिटः लिङ्गर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे सेसनः सेसन्क्षे नध्यै अध्ययीन् पुनः तुमर्थे सेन से तुमर्थे सेन से सेन् क्षे एकसैनध्यैन कसेण अध्यै अध्ययीन् अध्ययीन् कध्यैन् शध्यैन् तवै तवें तवेनः प्रयैरोहिष्यै अव्यतिष्यै दृशे विख्ये च शकिणमुल्कमुलौ ईश्वरेतो सुन्कसुनौ कृत्यार्थे तवैकेन्यत्वनः अवचक्षे च भावलक्षणे स्तेन् कृङ्वदिचरि हुतमि जनिभ्यस्तोऽसुन् सृपितृदोः कसून् अलङ्कल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा उदीचा माङ्गो व्यतिहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले आभीक्ष्णेमुच्च। धन्यवादः। सन्दर्भपद्मावती समानकर्तृकयोः पूर्वकाले आभीक्ष्णेन मुल्च न यज्जनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्या क्रोशे कृयत्कमुञ् स्वादुमि नमुल् अन्यतैवं कथमित्थं सिद्धा प्रयोगश्चेत् यथा योरसूया प्रतिवचने यथा तदयोरसूया प्रतिवचने कर्मणि दृशिविदोक्साकल्ये यावति विन्दजीवोः चर्मोदरयोः पूरे वर्षप्रमाणवुलोपश्चास्यान्यतरस्यां चेले क्वनोपेः निमूलसमूलयोः कष शुष्कचूर्णरूक्षेषु पिशः समूलकृतजीवेषु हुन्कृन्ग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायाम् अलमलम् समीक्तं तत्र त्रयस्त्रिंशे सूत्रे चेले क्नोपेः नाट् कनोपेः क्नो is half चेले क्नोपेः चेले क्नोपेः उत्तमं समीचीनं। नेक्स्ट श्यामला भगिनी। नमस्ते महोदय। नमस्कारः। नमस्ते महोदय।
नमस्कारः। अधिकरणे बन्धः संज्ञायां कर्त्रोर्जीव पुरुषयोर्निश् नश् नशिवोः ऊर्ध्वे शुषिपुरोः उपमाने कर्मणि च कषादिषु यथा विद्यनुप्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च कर्मकारणां सप्तम्यां चोपपीडरुधकर्षः समासस्तौ प्रमाणे च अपादाने परिप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विशिपति स्कन्दां व्याप्यमान सेव्यमानयोः अस्य तितृषोः क्रियान्तरे कालेषु नाम्न्यादिशिग्रहोः अव्यये यथा प्रेताख्याने कृत्वा नमुलौ तिर्यच्य पवर्गे तिर्यच्य पवर्गे। हाँ, धन्यवादः। तिर्यच्यपवर्गे उत्तमं। रामेश्वर महोदय। नमस्कार महोदय, सम्यक् श्रूयते वा? आमां सम्यक् श्रूयते। धातु संबंधे प्रत्ययाः क्रियासमभिहारे लोटो हृस्वौ वाचत्तद्भमोः समुच्चये अन्यतरस्यां यथा विच्चनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लिङ्गर्धे लेट् उपसंवादाः शङ्कयोच्च। तो उपरि तुमध्ये शेषेन कशेन अज्जैन् कज्जैन् सज्जैन् तवेनः प्रयैरोहिष्यै अव्यथिष्यै सम्यक् वा? अव्यथिष्यै प्रयैरोहिष्यै दृशे विख्ये च शकिनमुल्क्वमुलौ ईश्वरेतोषुन्कषुनौ कृच्चार्धे तवैकेन्यत्वनः अवचक्षे च भावलक्षणे स्थेन् कृञ्वदिशरि हुतमिजनिभ्यस्तो सुन् पुनः वदामि। भावलक्षणे स्थेन् केन्वदिचरि हुतमिजनिभ्यस्तोषन् भावलक्षणे स्थेन् कुन्वदिचरि हुतमिजनिभ्यस्तोषन् श्रुपितृदोः कसन् अलङ्खल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा उदीचामाङ्गो व्यतिहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले उपरि। धन्यवादः। सुब्बराव महोदय। नमस्कारः महोदय। नमस्कारः। समानकर्तृकयोः पूर्वकाले अपेक्ष्ये नमुल् च नायद्य न काङ्क्षे विभाषाग्रेपतम पूर्वेषु कर्मण्याक्रोशे क्रियकमुयि स्वादिमि नमुल् अन्यतैवं कथमित्थं सिद्धा प्रयोगश्चेत्
यथा यथा तथयो रसूया प्रतिवचने कर्मणि कर्मणि दृशिविदो साकल्ये यावति विन्दजीवोः चर्मोदरयो पूरेः वर्षप्रमाण मूलोपश्चास्यान्यतरस्यां चेलेक्नोपेः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु पिशः समूलाकृतजीवेषु हृन्क्रीग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायां कर्त्रोर्जीवपुरुषयोर्निशिवहोः अलम् अलम् धन्यवादः नमस्कारः महोदय नमस्कारः anyone else who would like to chant kindly raise your hand Sonia Bhagini नमस्कारः नमस्कारः कर्त्रोर्जीवपुरुषयोर्नाशिबहोः ऊर्ध्वे शोषिपूरोः उपमाने कर्मणि च कषादिषु यथा विधान्युपयोगः यथा विध्यनुप्रयोगः यथा विध्यनुप्रयोगः कषादिषु यथा विध्यनुप्रयोगः उपदंशास्त्रतृतीयायां हंसार्थानां च समानकर्मकानां सप्तम्यां चोपपीडरुधकर्षः समासत्तौ प्रमाणे च अपादानि परीप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिप्स्यमाने च विशिपतिपदिस्कन्दां व्याप्यमानः सेव्यमानयोः अस्य तितृषोः क्रियान्तरे कालेषु नम्न्यादिशिग्रहोः अव्यये यथाभिप्रेताख्याने कृण्यक्त्वाग्नमुलौ तीर्यच्यापवर्गे स्वाङ्गे तस्प्रत्यये कृभ्वोः धन्यवादः सम्यक् अखिला शेषाद्रि भगिनी नमस्ते महोदय श्रूयते वा इदानीं आमां श्रूयते धातुसम्बन्धे प्रत्ययाः क्रियासमभिहारे लोट् लोटो ह्रस्वौ वा च तद्ध्वमोः समुच्चयेऽन्यतरस्यां यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिटः लिङर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे से सेन से सेन् से कसेन ध्येय अध्यीन् कद्ध्यै कद्धीन् श्रद्ध्यै श्रद्धीन् तवै तवें तवेनः प्रयैरोहिष्यै अव्यथिष्यै दृशे विख्ये च शकिनमुल् कमुलौ ईश्वरेतोऽसुन् कसुनौ कृत्यार्थे तवै केन्यत्वनः अवचक्षे च भावलक्षणे स्थेन् कृङ्वदि चरिहुतमिजनिभ्यस्तोऽसुन् सृपितृदोः कसुन् अलङ्खल्वोः प्रतिषेधयोः प्राचाक्त्वा उदीचामाङो व्यतिहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले वदामि वा महोदय धन्यवादः धन्यवादः गीता कृष्णमूर्ति भगिनी कुत्र महोदय 21तः अस्तु श्रीगुरुभ्यो नमः आभिक्षण्येऽण्णमुल् च न यध्यनाकाङ्क्षे विभाषा पुनः वदतु न यद्यनाकाङ्क्षे तत्र महाप्राणः नास्ति क्षम्यतां महोदय विभाषा ग्रे प्रथम
पूर्वेषु कर्मण्याक्रोशे क्रुयि खमुयि सम्यक् वा स्वादुमि नमुल् अन्यथैवं what is that अन्यथैवंक भमित्यर्थं सु अन्यथैवंक थमित्थंसु सिद्धा प्रयोगश्चेत् यथा तथ योरसूया प्रतिवचने कर्मणि दृशि विदोत्साकल्ये यावति विन्दा जीवोः चर्मोदरयोः पुरेः where is that gone it's there gone now there it is please kinchit yes चर्मोदय ओके वर्ष प्रमाण ऊलोपश्चास्यान्यतरस्यां चेले क्नोपिः निमूल समूलयोः चेले क्नोपेः चेले क्नोपेः निमूल समूलयोः कषः कचूर्ण रूक्षेषु पिशः शुष्कचूर्ण रूक्षेषु पिशः समूलाकृतजीवेषु हङ्कृग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे वन्धः धन्यवादाः सुब्बलक्ष्मी भगिनी नमस्काराः अधिकरणे बन्धः संज्ञायां कर्त्रोर्जीवपुरुषयोर्नशिवहोः ऊर्ध्वे शुशिपूरोः उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च समानकर्मकाणां सप्तम्यां चोपपीडरुद्धकर्षः समासक्तौ प्रमाणे च अपादाने परीप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विशिपतिपदि स्कन्दां व्याप्यमाना सेव्यमानयोः अस्य तितृषोः क्रियान्तरे कालेषु नाम्न्यादिशिग्रहोः अव्यये यथाभिप्रेताख्याने कृयत्वाणमुलौ तिर्यच्यपवर्गे स्वाङ्गे तस्य स्वाङ्गे तस्य प्रत्यये कृभ्वोः धन्यवादः महोदय एकवारं नवमसूत्रं वदति वा नवमं वा तुमत्थे से सेन से सेन क्षे कसे नथ्यै अथ्यैन् कथ्यै कथ्यैन् शथ्यै शथ्यैन् तवै तवें तवेनः धन्यवादः महोदय यदि अन्यः कोऽपि वक्तुमिच्छति वा अहं वदामि महोदय शान्ति शान्ति भगिनी वदतु भगिनी नमस्कारः नमस्कारः धातु संबंधे प्रत्ययाः क्रिया समभिहारे लोटो हिस्वौ वाच तद्वमोः समुच्चयेन्यतरस्यां यथा विद्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिटः लिडर्ते लेट् उपसंवादा शङ्कयोश्च तुमर्ते से सेन से सेंसे कसेनद्यै अद्यैन् कद्यै कद्यैन् शद्यै शद्यैन् तवै
तवेनः प्रयै रोहिष्यै अव्यतिष्यै दृशे विक्ये च शकिनमुल्कमुलौ ईश्वरे तोऽसुन्कसुनौ कृत्यार्थे तवैकेन्यत्वनः अवचक्षे च भावलक्षणे स्तेन क्रीं वदिचरि हुतमि जनिभ्यस्तोऽसुन् रूपितृधोः कसुन् अलङ्कल्वोः प्रतिषेधयोः प्राचाङ्क्त्वा उदीचां माङ्गो व्यतिहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले आभीक्षण्येन मुल्च न यद्यनाकाङ्क्ष। धन्यवादः महोदय। धन्यवादः। भरणेश्वरी भगिनी। नमस्ते महोदय। कर्तृकयोः पूर्वकाले आभीष्णये नमुल्च न यद्घनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे क्रिय कमुञ्य स्वाधुमि नमुल् Swadumi. There is no Mahaprana there. Swadumi. Swadhumi namul Swadumi. Dumi. It is not Swadhumi. Swadumi. Swadhumi namul. Still, I hear that Mahaprana. That is Alpaprana, no? Do. Correct. But I am hearing the Mahaprana. Swadumi namul. Swadhumi namul. Now it is okay. Still, I am hearing Mahaprana itself. Swadumi namul. Swadhumi namul. Okay. Anyataivam kadamittansu siddha prayogascheta. Siddha prayogaschet. Siddha prayogeschet yadha tadhayorasuya pradivachane karmani त्रिषि विधो साकल्ये यावदी विन्धजीवोः चर्मोधरयोः पुरेह वर्क्षप्रमाणौलोपक्षास्यान्यतरस्यां चेलेग्नोपेः निमूलसमूलयोः कषः शुष्कचूर्णरुक्षेषु पिशः समूलाकृतजीवेषु हन्कृङ्क्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायाम् कर्त्रोर्जीव पुरुषयोर्नर्षिवहोः ऊर्ध्वे शुशुपूरोः एकं क्षणं कर्त्रोर्जीव पुरुषयोर्नशिवहोः कर्त्रोर्जीव पुरुषयोर्नशिवहोः सही है। ऊर्ध्वे शुशुपूरोः उपमाने कर्मणि च कषाधिषु यथा विध्यनुप्रयोगः उपधंशस्तृतीयायां एकं क्षणं
There is no Mahaprana there. Upadamshastritiyayam. उपधंसस्तृतीयायां Upadamsha. Upadamsha. उपधंश You are telling उपधंश Upadamsha. It is not Upadamsha. Upadamsha. उपदंश Hmm. उपदंशस्तृतीयायां हिंसार्थानां च कर्मकानां सप्तम्यां चोपपीढ रुधकर्षः समासत्तौ प्रमाणे च अपाधाने परीप्सायां There also, द्वितीयायां wherever there is the, you are tending to tell Mahaprana. Apadane, Dvitiyayam. Okay. अपदाने परीप्सायां till that Mahaprana is heard. See again, Dvitiya. It is not Dvitiya. Dvitiya. द्वितीयायां च You need to practice that a little with me. It is slightly heard. Okay. I don't know how to. Means I am spelling as a DH. Correct. DH. It is just D. It should be DA. Okay. Correct. Okay. Swangeng dhruve. Swangher dhruve. स्वाङ्घेर् ध्रुवे परिक्लिक्ष्यमाने च विधिपदिस्कन्धां व्याप्स्यमाना सेव्यमानयोः. See again in this sutra also, Vishipati Padi Skandam. Padi Skandam. No Mahaprana. Okay. Vidipati Vishipati. विशिपधि पदिस्कन्धां व्याप्यमाना सेव्यमानयोः अस्यधि. It is for you, involuntarily you are telling Mahaprana. In the place of Alpaprana, you are telling Mahaprana. Maybe you have to be more conscious of what you are chanting. Maybe after this, have a recorder, say in the mobile itself, record say 10 or 20 sutras and listen to what you are saying. That will help you know what is the actual pronunciation which is being heard by others. Only then you will get to know what you are pronouncing. Till then, we will not get to know what mistake we are doing. So if you just record it and listen to that, it will be very clear for you. Okay, धन्यवादः. अस्यधि त्रिशोः क्रियान्तरे कालेषु नास्याधि नाम्यादि शीघ्रहोः अव्यये यदाभिप्रेताख्याने क्रियत्वानमूलौ. अव्यये यदाभिप्रेताख्याने क्रियत्वानमूलौ तिर्यच्यपवर्गे स्वाङ्घे तस्प्रत्यये कृपोः नाधात्. अलमलं अस्तु धन्यवादः. धन्यवादः. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. येन धौता गिरपुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नन् तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्. श्रूयते वा विहान्? अथ तृतीयाध्याये चतुर्थः पादः.
अथ पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः स्वाङ्गे तस्प्रत्यये कृभ्वोः स्वाङ्गे तस्प्रत्यये कृभ्वोः स्वाङ्गे तस्प्रत्यये कृभ्वोः नाधार्थप्रत्यये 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 च्व्यर्थे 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 तूष्णीमि भुवः तूष्णीमि भुवः तूष्णीमि भुवः अन्वच्यानुलोम्ये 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 शकधृषज्ञा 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 ग्लाघटरभ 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 लभ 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 क्रमसहार्हास्त्यर्थेषु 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 तुमुन् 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 पर्याप्ति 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 वचनेष्वलमर्थेषु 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 पर्याप्तिवचनेषु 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 अलमर्थेषु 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 कर्तरिकृत् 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 भव्यगेयप्रवचनीय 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 उपस्थानीय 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 जन्याप्लाव्यापात्या वा जन्याप्लाव्यापात्या वा जन्याप्लाव्यापात्या वा लः कर्मणि च भावे लः कर्मणि च भावे लः कर्मणि च भावे कर्मकेभ्यः कर्मकेभ्यः लः कर्मणि लः कर्मणि च भावे च कर्मकेभ्यः लः कर्मणि च भावे च कर्मकेभ्यः तयोरेव कृत्यक्तखलर्थाः तयोरेव कृत्यक्तखलर्थाः तयोरेव कृत्यक्तखलर्थाः आदिकर्मणिक्तः कर्तरि च आदिकर्मणिक्तः कर्तरि च आदिकर्मणिक्तः कर्तरि च गत्यर्था कर्मक गत्यर्था कर्मक गत्यर्था कर्मक श्लिषशींस्था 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 आसवसजनरुह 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 जीर्यतिभ्यश्च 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 दाशगोघ्नौ सम्प्रदाने दाशगोघ्नौ सम्प्रदाने दाशगोघ्नौ सम्प्रदाने
भीमादयोपादाने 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 ताभ्यां ताभ्याम् अन्यत्रोणादयः अन्यत्रोणादयः तोदिकरणे तोधिकरणे तोदिकरणे च तोधिकरणे च द्रव्यगति प्रत्यवसानार्थेभ्यः प्रत्यवसानार्थेभ्यः पुनः वदतु द्रव्यगति प्रत्यवसानार्थेभ्यः लस्य तिप्तस्झि सिप्तस्थ मिब्वस्मस् ताताञ्झ थासाथान्ध्वम् इड्वहिमहिं तिप्तस्झिसिप्तस्थमिब्वस्मस्ताताञ्झथासाथाध्वमिड्वहिमहिं टित आत्मने पदानान्तेरे टित आत्मने पदानान्तेरे थासस्से लिटस्तझयोरेशिरेच लिटस्तझयोरेशिरेच परस्मैपदानां नळतुसुस्थलथुसणल्वमाः नलतुसुस्थलथुसणल्वमाः नलतुसुस्थलथुसणल्वमाः नल् अतुस् उस् वदतु नलतुसुस् थल् अथुस् थल्अथुस नल्वमाः नल्वमाः नलतुसुस्थलथुसणल्वमाः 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 we should split and practice, then we should join three sets together and then try to tell. Nalatusuस्थलथुसणल्वमाः नलतुसुस्थलथुसणल्वमाः विदो लटो वा
विदोलटो वा विदोलटो वा ब्रुवः पञ्चानामादित आहो ब्रुवः ब्रुवः पञ्चानामादित आहो ब्रुवः ब्रुवः पञ्चानामादित आहो ब्रुवः लोटो लङ्वत् लोटो लङ्वत् येरुः एरुः एरुः सेर्ह्यपिच्च सेर्ह्यपिच्च वा छन्दसि वा छन्दसि मेर्निः मेर्निः आमेतः आमेतः तवाभ्यां वामौ सवाभ्यां वामौ आडुत्तमस्य पिच्च आडुत्तमस्य पिच्च येत ऐ एत ऐ डेटोडाटौ लेटोडाटौ आत ऐ वैतोऽन्यत्र वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु इतस्तलोपः परस्मैपदेषु स उत्तमस्य स उत्तमस्य नित्यङ्गितः नित्यङ्गितः इतश्च तस्थस्तमिपान्तान्तन्तामः तस्थस्थमिपां तान्तन्तामः तस्थस्तमिपां तान्तन्तामः तान्तन्तामः लिङ्गस्सीयुट् लिङ्गस्सीयुट् यासुट् परस्मैपदेषु यासुट् परस्मैपदेषु उदात्तो ङिच्च उदात्तो ङिच्च किदाशिषि किदाशिषि झस्यरन् इटोत् इटोत् सुट् थिथोः सुट्तिथोः झेर्जुस् झेर्जुस् सिजभ्यस्तविदिभ्यश्च सिजभ्यस्तविदिभ्यश्च आतः लङः शाकटायनस्यैव द्विषश्च तिंशित् सार्वधातुकम् आर्धधातुकं शेषः लिट् च लिङाशिषि लिङाशिषि पुनः वदतु लिङाशिषि इदानीं द्वितीयवारम् उक्तवान् सम्यक् उक्तवान् लिङाशिषि छन्दस्युभयथा धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिटस्तस्थस्तमिपां सप्तदश धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिटस्तस्थस्थमिपां सप्तदश धातुसम्बन्धे समानाधिकरणे स्वाङ्गे लिटस्तस्थस्थमिपां सप्तदश
इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः इति पाणिनीयसूत्रपाठे तृतीयाध्याये चतुर्थः पादः उत्तमं सम्यक् उक्तवान् विहान् वयम् इदानीं चतुर्थपादस्य द्वितीयभागस्य प्रथमकक्षां समापितवन्तः यूयं सर्वे इदानीम् अष्टाध्यायी सूत्रपठने कथने च निष्णाताः यु आर् आल् बिकम् एक्स्पर्ट्स् इन् chanting Ashtadhyayi. So the teaching is only a formality, but still from Guru Mukha, if you learn the sutra, it will stay in your memory. If somebody teaches you and you learn it, you repeat twice. Like that, ideally we should report 5, minimum 10 or 5 classes we have to do like that. But since we are all become experts, we are doing 3 classes. But any doubts you have in the further 3 classes where we are explaining and we are making you recite, please use that 3 classes to practice reciting. Even if you see and tell, it is okay. Make sure you get the sutras right. Reading first, reading and fluent reading. As soon as you see the sutra, you should be able to chant. If you see the book, it's okay. Langasha katayana seva vishascha tingsit sarvadatukam ardhadatukam shedha litcha linga shashi chanda sivayata. Like that, you should be able to quickly do the flow. That is the expertise you should get in the class. After the class at home, you have to sit and by heart. Try to keep on telling or listening so that now automatically, for people who are unable to by heart, automatically it enters into your subconscious mind and you can by heart the sutras. Okay. We will stop here. We'll continue. Next week we will continue the class. येनाक्षरसमां नायमधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. सर्वेभ्यः नमस्कारः.